विष्णवे नमः ॐ विश्वस्मै नमः ॐ विश्वस्वरूपाय नमः ॐ विश्रुद्धाय नमः ॐ विश्वम्बराय नमः ॐ विश्वक्सेनाय नमः ॐ विश्वकर्मणे नमः ॐ विश्वान्तर्भूताय नमः ॐ विश्वकारणकर्ताय नमः ॐ विधिसंस्तुताय नमः ॐ वैकुण्ठजिष्णवे नमः ॐ वरवेङ्कटसहिष्णवे नमः ॐ वेदात्मने नमः ॐ सुरेशाय नमः ॐ सर्वेश्वराय नमः ॐ सारसाक्षाय नमः सहस्राक्षाय नमः ॐ सहस्रशीर्षाय नमः ॐ सर्वस्वमय नमः ॐ सुराध्यक्षाय नमः ॐ स्वयंभुवाय नमः ॐ सर्वसिद्धाय नमः ॐ सर्वानन्दप्रमथनाय नमः सृष्टिकारणकर्ताय नमः ॐ स्थितिकालरूपाय नमः ॐ सत्कृतानुभूताय नमः ॐ सर्वशुभप्रदाय नमः ॐ सप्तऋषिशाय नमः ॐ सर्वजीवादाराय नमः ॐ सप्तलोकसमुद्रात्मने नमः ॐ सप्तशिरशेषतल्पाय नमः ॐ सत्पुरुषप्रकाशाय नमः ॐ समस्तकोटिसदृशात्मने नमः ॐ त्रिलोकात्मने नमः ॐ त्रिलोकरक्षाय नमः ॐ त्रिकालरूपाय नमः ॐ त्रिमूर्तिरूपाय नमः ॐ त्रिजगद्वन्दिताय नमः ॐ त्रिविक्रमशम्भुवे नमः ॐ बृहदेशविश्वेश्वराय नमः ॐ ब्रह्मानन्दसुपूजिताय नमः ॐ बुधगणपण्डिताय नमः ॐ भूतगणाधिपतये नमः ॐ ब्रह्माद्यमरप्रभुवे नमः पञ्चभूतात्मने नमः ॐ शिवकेशवाय नमः ॐ अभीष्टप्रदाय नमः ॐ आदिपुरुषाय नमः ॐ अभयवरदाय नमः ॐ अक्षयनिधिये नमः ॐ अक्षयदामिने नमः ॐ अनन्तानन्ताय नमः लिक्पालकप्रभुवे नमः ॐ चक्रधराय नमः ॐ ॐशीलेशाय नमः ॐ शरणागतमत्सराय नमः ॐ त्रिगुणातीताय नमः ॐ चितक्रोधकल्पाय नमः ॐ ॐनानन्दपरमात्मने नमः ॐ जगत्कारणसिन्धुवे नमः ॐ पार्थसारथिये नमः ॐ परमपूजिताय नमः ॐ परमानन्दसिन्धुवे नमः ॐ रलितामहोदराय नमः ॐ पूर्णप्रज्ञाय नमः ॐ नरनारायणाय नमः ॐ किलैश्वर्यसाक्षाय नमः ॐ कल्पवृक्षाय नमः ॐ कलिविकल्परक्षाय नमः ॐ क्लेशविभञ्जनाय नमः ॐ कलविकरणाय नमः ॐ कूर्मपीठस्थिताय नमः ॐ मकळङ्गकरुणासिन्धुवे नमः न्दर्पशमनाय नमः ॐ निसर्गदामाय नमः देवादिदेवाय नमः ॐ धरणीशसुरेश्वराय नमः ॐ धर्माध्यक्षाय नमः ॐ ध्यानानन्दहदयात्मने नमः ॐ धनिकागेशसमाश्रिताय नमः ॐ दण्डादेशाय नमः ॐ दारिद्र्यध्वंसनाय नमः ॐ ॐकारस्वरूपाय नमः ॐ शेषभूषणाय नमः ॐ षोडशभुजविष्णवे नमः ॐ षोडशविधिसंस्तुताय नमः ॐ योगीस्वरूपाय नमः ॐ प्रसन्नवदनाय नमः ॐ वासुदेवाय नमः ॐ वसुदैवस्वरूपाय नमः ॐ नैकमायाय नमः ॐ महिमाद्भुतारणाय नमः ॐ भक्ताभीष्टप्रदाय नमः ॐ परमाधृष्यशम्भुवे नमः योगिजनसुप्रसन्नाय नमः ॐ द्वैताद्वैतसमाश्रिताय नमः ॐ वर्णाश्रमधर्माध्यक्षाय नमः ॐ परमानन्दसिन्धुवे नमः ॐ मुख्यप्राणप्रीतात्मने नमः ॐ प्राणानन्दहृदयात्मने नमः प्रणवनादौकारज्योतिषे नमः ॐ प्रधानपुरुषोत्तमाय नमः ॐ सिन्धूरप्राणताय नमः ॐ वरवेङ्कटनाथाय नमः ॐ श्रीगर्भवक्षस्थलनिवासाय नमः ॐ सद्भक्तवत्सलाय नमः ॐ सर्च्चिदानन्दप्रीतात्मने नमः ॐ महाविष्णुविश्वविराटरूपाय नमः